श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् 11 सर्गः। अग्रतप्रयौ रामः सीता मध्ये सुशोभना पृष्ठतस्तु धनुर्पाणिः लक्ष्मणः अनुजगामः। तौ पश्यमानौ विविधान् शैलप्रस्थान् वनानि च नदीश्च विविधाः रम्या जग्मतुः सह सीतया सारसांश्चक्रवांश्च नदीपुलिनचारिणः सरांसि च स पद्मानि युतानि जलजैः खगैः यूतबद्धांश्च पृषतान् मदोन्मत्तान् विषाणिनः महिषांश्च वराहांश्च गजांश्च द्रुमवैरिणः ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे ददृशुः सहिता रम्यं तटाकं योजन अयुतं पद्मपुष्पकरसंवादं गजयूतैः अलङ्कृतं सारसैः हंसकादम्बैः सङ्कुलं जलजातिभिः प्रसन्नसलिले रम्ये तस्मिन् सरसि शुश्रुवे गीतवादित्रनिर्घोषः न तो कश्चन दृश्यते। ततः कौतूहलात् रामः लक्ष्मणश्च महारथः मुनिं धर्मभृतं नाम प्रष्टुं सम् उपचक्रमे इदम् अत्यद्भुतं श्रुत्वा सर्वेषां नो महामुनेः कौतूहलं महज्जातं किमिदं साधु कथ्यतां तेन एव मुक्तः धर्मात्मा राघवेण मुनिः तदा प्रभावं सरसः क्षिप्रम् आख्यातुम् उपचक्रमे इदं पञ्चाप्सरः नाम तटाकं सार्वकालिकं निर्मितं तपसा राम मुनिना माण्डकर्णिना सहितेपे तपस्तीव्रं माण्डकर्णि महामुनिः दशवर्षसहस्राणि वायुभक्षः जलाशये ततः प्रव्यतिताः सर्वे देवाः स अग्निपुरोगमाः अब्रुवन् वचनं सर्वे परस्परसमागताः अस्माकं कस्यचित् संस्थानं येष प्रार्थ्यते मुनिः इति संविघ्नमनसः सर्वे तत्र दिवौकसः ततः कर्तुं तपोविघ्नं सर्वदेवैः नियोजिताः प्रधान अप्सरसः पञ्च विद्युच्चलितवर्चसः अप्सरोभिः ततस्ताभिः मुनिः पर अवरः नीतः मदनवश्यत्वं देवानां कार्यसिद्धये ताश्चैव अप्सरसः पञ्च मुनेः पत्नीत्वम् आगताः तटाके निर्मितं तासां तस्मिन् अन्तर्हितं गृहं तत्र एव अप्सरसः पञ्च निवसन्त्यः यथा सुखं रमयन्ति योगातु मुनिं यौवनम् आस्थितं तासां सङ्क्रीडमानानां एष वादित्रनिस्वनः श्रूयते भूषणोन्मिश्रः गीतशब्दः मनोहरः आश्चर्यम् इति तस्य एतद्वचनं भावितात्मनः राघवः प्रतिजग्राह सह भ्रात्रा महायशाः एवं कथयमानः स ददर्श आश्रममण्डलं कुशचीरपरिक्षिप्तं ब्राह्म्या लक्ष्म्या समावृतम् प्रविश्य सह वैदेह्या लक्ष्मणेन च राघवः तदा तस्मिन् सकाकुत्स्थः श्रीमत्या आश्रममण्डले उषित्वा स सुखं तत्र पूज्यमानः महर्षिभिः जगाम च आश्रमान् तेषां पर्यायेण तपस्विनां येषाम् उषितवान् स पूर्वं सकाशे स महा अस्त्रवित् क्वचित् परिदशान् मासान् एकसंवत्सरं क्वचित् चतुरः मासान् पञ्च षट् च परान् क्वचित् अपरत्र अधिकान् मासान् अद्यर्धम् अधिकं क्वचित् तीन् मासान् अष्टमासांश राघवः निवसत्सुखं तत्र संवसतः तस्य मुनीनाम् आश्रमेषु वै रमतश्च आनुकूल्येन ययुः संवत्सरात् 10 परिसृत्य च धर्मज्ञः राघवः सह सीतया सुतीक्ष्णस्य आश्रमपदं पुनरेव आजगामः स तम् आश्रममागम्य मुनिभिः परिपूजितः तत्रापि निवसत् रामः किञ्चित् कालमरिन्दमः अथ आश्रमस्थः विनयान् कदाचित् तं महामुनिम् उपासीनः सकाकुत्स्थः सुतीक्ष्णमिदमब्रवीत् अस्मिन् अरण्ये भगवान् अगस्त्यः मुनिसत्तमः वसति इति मया नित्यं कथाः कथयतां श्रुतं न तु जानामि तं देशं वनस्य अस्य महत्तया कुत्र आश्रमपदं रम्यं महर्षेः तस्य धीमतः प्रसादार्थं भगवतः स अनुजः सह सीतया अगस्त्यम् अधिगच्छेयं
अभिवादयितुं मुनिं मनोरथः महान् एष हृदि सम्परिवर्तते यद् अहं तं मुनिवरं शुश्रूषयेयम् अपि स्वयम् इति रामस्य स मुनिः श्रुत्वा धर्मात्मनः वचः श्रुतीष्णः प्रत्युवाच इदं प्रीतः दशरथात्मजम् अहमपि एतदेव त्वां वक्तुकामः स लक्ष्मणम् अगस्त्यम् अभिगच्छ इति सीतया सह राघव दिष्ट्या तु इदानीम् अर्थे अस्मिन् स्वयमेव ब्रवीषि माम् अयमाख्यामि ते राम यत्र अगस्त्यः महामुनिः योजनानि आश्रमात् तात याहि सच्चत्वारि वै ततः दक्षिणेन महान् श्रीमान् अगस्त्य भ्रातुः आश्रमः स्थलीप्रायवनोद्देशे पिप्पलीवनशोभिते बहुपुष्पफले रम्ये नानाविघनादिते पद्मिन्यः विविधाः तत्र प्रसन्नसलिलाशयाः हंसकारण्डवा कीर्णाः चक्रवाक उपशोभिताः तत्र एकां रजनीं व्युष्य प्रभाते रामगम्यतां दक्षिणां दिशमास्ताय वनकण्डस्य पार्श्वतः तत्र अगस्त्य आश्रमपदं गत्वा योजनम् अन्तरम् रमणीये वनोद्देशे बहुपादशोभिते रंस्यते तत्र वैदेही लक्ष्मणश्च त्वया सह सही रम्यः वनोद्देशे बहुपादपसंयुतः यदि बुद्धिः कृता द्रष्टुम् अगस्त्यं तं महामुनिम् अद्य एव गमने बुद्धिं रोचयस्व महामते इति रामः मुनेः श्रुत्वा सह भ्रात्रा अभिवाद्य च प्रतस्ते अगस्त्यम् उद्दिश्य स अनुगः सह सीतया पश्यन् वनानि चित्राणि पर्वतांश्च अभ्रसन्निभान् सरांसि सरितश्चैव पतिमार्गवशान् सुतीक्ष्णेन उपदिष्टेन गत्वा तेन पता सुखम् इदं परमसंहृष्टः वाक्यं लक्ष्मणमब्रवीत् एतदेव आश्रमपदं नूनं तस्य महात्मनः अगस्त्यस्य मुनेः भ्रातुः दृश्यते पुण्यकर्मणः यथा हि इमे वनस्य अस्य ज्ञाताः पतिसहस्रशः सन्नताः फलभारेण पुष्पभारेण च द्रुमाः पिप्पलीनां च पक्वानां वनात् अस्मात् उपागतः गन्धो अयं पवन उच्छिप्तः सहसा कटुक उदयः तत्र स दृश्यन्ते संक्षिप्ताः काष्ठसञ्चयाः लूनाश्च परिदृश्यन्ते दर्भा वैडूर्यवर्चसः एतच्च वनमध्यस्थं कृष्ण अभ्रशिखरोपमम् पावकस्य आश्रमस्तस्य धूमाग्रं दृश्यते विविक्तेषु च तीर्थेषु कृतस्नानादिजातयः पुष्पोपहारं कुर्वन्ति कुसुमैः स्वयमर्जितैः ततः सुतीक्ष्णवचनं यथा सौम्य मया श्रुतम् अगस्त्यस्य आश्रमः भ्रातुः नूनम् एष भविष्यति निगृह्य तरसा मृत्युं लोकानां हितकामयया यस्य भ्रात्रा कृता इयं दिक्शरण्या पुण्यकर्मणा इह एकदा किल क्रूरः वातापिः अपि च इल्वलः भ्रातरौ सहितौ आस्थां ब्राह्मणघ्नौ महा असुरौ धारयन् ब्राह्मणं रूपम् इल्वलः संस्कृतं वदन् आमन्त्रयति विप्रान् श्राद्धम् उद्दिश्य निर्गृणः भ्रातरं संस्कृतं कृत्वा ततस्तं मेषरूपिणं तान् द्विजान् भोजयामास श्राद्धदृष्टेन कर्मणा ततो भुक्तवतां तेषां विप्राणाम् इल्वलः अब्रवीत् वातापे निष्क्रमस्व इति स्वरेण महता वदन् ततो भ्रातुः वच श्रुत्वा वातापिः मेषवत् नधन् भित्त्वा शरीराणि ब्राह्मणानां विनिष्पतत् ब्राह्मणानां सहस्राणि तैः एवं कामरूपिभिः विनाशितानि संहृत्य नित्यशः पिशित अशनैः अगस्त्येन तदा देवैः प्रार्थितेन महर्षिणा अनुभूय किल श्राद्धे भक्षितः स महासुरः ततः सम्पन्नम् इत्युक्त्वा दत्त्वा हस्ते अवनेजनं भ्रातरं निष्क्रमस्व इति च इल्वलः अभाषत स तदा भाषमाणं तु भ्रातरं विप्रघातिनम् अब्रवीत् प्रहसन् धीमान् अगस्त्यः मुनिसत्तमः कुतः निष्क्रमितुं शक्तिः मया जीर्णस्य रक्षसः भ्रातुः तु मेषरूपस्य गतस्य यमसाधनम् अतः तस्य वचः श्रुत्वा भ्रातुः निधनसंश्रितम् प्रदर्शयितुमारेभे मुनिं क्रोधनात् निशाचरः सः
अभ्यद्रवद्विजेन्द्रं तं मुनिना दीप्ततेजसा चक्षुषा अनलकल्पेन निर्दग्धः निधनं गतः तस्य अयम् आश्रमः भ्रातुः तटाकवनशोभितः विप्र अनुकम्पया येन कर्म इदं दुष्करं कृतम् एवं कथयमानस्य तस्य सौमित्रिणा सह रामस्य अस्तङ्गतः सूर्यः सन्ध्याकालः अभ्यवर्तत उपास्य पश्चिमां सन्ध्यां सह भ्रात्रा यथाविधि प्रविवेश आश्रमपदं तं ऋषिं च अभ्यवादयत् सम्यक् प्रतिगृहीतस्तु मुनिना तेन राघवः न्यवसत्तां निशाम् एकां प्राश्य मूलफलानि च तस्यां रात्र्यां व्यतीतायाम् उदिते रविमण्डले भ्रातरं तम् अगस्त्यस्य आमन्त्रयत राघवः अभिवादये त्वां भगवन् सुखम् अस्मि उषितः निशाम् आमन्त्रये त्वां गच्छामि गुरुं ते द्रष्टुम् अग्रजं गम्यतामिति तेन उक्तः जगाम रघुनन्दनः यथा उद्दिष्टेन मार्गेण वनं तच्च अवलोकयन् नीवारान् पनसान् सालान् बञ्जुलान् तिनिशांस्तथा चिरीबिल्वान् मधुकांश्च बिल्वान् अथ च तिन्दुकान् पुष्पितान् पुष्पित अग्राभिः लताभिः उपशोभितान् ददर्श रामः शतशः तत्र कान्तारपादपान् हस्तैः विमृदितान् वानरैः उपशोभितान् मत्तैः शकुनिसङ्गैश्च शतशः प्रतिनादितान् ततो अब्रवी समीपस्थं रामः राजीवलोचनः पृष्ठतो अनुगतं वीरं लक्ष्मणं लक्ष्मीवर्धनं स्निग्धपत्रा यथा वृक्षा यथा क्षान्ता मृगद्विजाः आश्रमः नातिदूरस्थः महर्षेः भावितात्मनः अगस्त्य इति विख्यातः लोके स्वेन एव कर्मणा आश्रमः दृश्यते तस्य परिश्रान्तश्रमापहः प्राज्यधूमकुलवनश्क्षीरमाला परिष्कृतः प्रशान्तमृगयूतश्च नाना शकुनि नादितः निगृह्य तरसा मृत्युं लोकानां हितकाम्यया दक्षिणादिक्कृता येन शरण्या पुण्यकर्मणा तस्य इदम् आश्रमपदं प्रभावात् यस्य राक्षसैः दिगियं दक्षिणा त्रासात् दृश्यते न उपभुज्यते यदा प्रभृति च आक्रान्ता दिगियं पुण्यकर्मणा तदा प्रभृति निर्वैराः प्रशान्ताः रजनीचराः नाम्ना च इयं भगवतः दक्षिणा दिक्प्रदक्षिणा प्रतिथा त्रिषु लोकेषु दुर्दशा क्रूरकर्मभिः मार्गं निरोद्धुं सततं भास्करस्य अचलोत्तमः सन्देशं पालयन्तस्य विन्ध्यशैलः न वर्धते अयं दीर्घायुषस्तस्य लोके विश्रुतकर्मणः अगस्त्यस्य आश्रमः श्रीमान् विनीतमृगसेवितः एष लोकार्चितः साधुः हिते नित्यं रतः सताम् अस्मान् अधिगतान् एष श्रेयसा योजयिष्यति आराधयिष्यामि अत्र अहम् अगस्त्यं तं महामुनिं शेषं न वनवासस्य सौम्य वत्स्यामि अहं प्रभो अत्र देवाः सगन्धर्वाः सिद्धाश्च परमऋषयः अगस्त्यं नियत आहाराः सततं पर्युपासते न अत्र जीवेत मृषावादी क्रूरः वा यदि वा षटः नृशंसः पापवृत्तः वा मुनिरेश तथाविधः अत्र देवाश्च यक्षाश्च नागाश्च पतगैः सह वसन्ति नियत आहाराः धर्ममाराधयिष्णवः अत्र सिद्धाः महात्मानः विमानैः सूर्यसन्निभैः त्यक्त्वा देहान् देहैः स्वर्याताः परमर्षयः यच्छत्वम् अमरत्वं च राज्यानि विविधानि च अत्र देवाः प्रयच्छन्ति भूतैः आराधिताः शुभैः आगताः स्म आश्रमपदं सौमित्रे प्रविश अग्रतः निवेदय इह मां प्राप्तं ऋषये सह सीतया इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 11 सर्गः सीतारामाभ्यां नमः 12 सर्गः स प्रविश्य आश्रमपदं लक्ष्मणः राघवानुजः अगस्त्य शिष्यम् आसाद्य वाक्यमेतदुवाचः राजा दशरथो नाम ज्येष्ठः तस्य सुतो बली रामः प्राप्तः मुनिं द्रष्टुं भार्यया सह सीतया लक्ष्मणः नाम तस्य अहं भ्राता तु अवरजः हितः अनुकूलश्च भक्तश्च यदि ते श्रोत्रमागतः ते वयं वनम् अत्युग्रं प्रविष्टाः पितृशासनात् द्रष्टुमिच्छामहे सर्वे भगवन्तं निवेद्यतां तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य तपोधनः तथा इति उक्त्वा अग्निशरणं प्रविवेश निवेदितुं सा प्रविश्य मुनिश्रेष्ठं तपसा दुष्प्रदर्शनं कृत अञ्जलिः उवाच इदं राम आगमनम् अञ्जसा यथा उक्तं लक्ष्मणेन एव शिष्यः अगस्त्यस्य सम्मतः
पुत्रौ दशरथस्य इमौ रामः लक्ष्मण एव च प्रविष्ट्वा आश्रमपदं सीतया सह भार्यया द्रष्टुं भवन्तमायातौ शुश्रूषार्थम् अरिन्दमौ यद् अत्र अनन्तरं तत् त्वाम् आज्ञापयितुम् अर्हसि। ततः शिष्यादुपश्रुत्य प्राप्तं रामं स लक्ष्मणं वैदेहीं च महाभागाम् इदं वचनमब्रवीत्। दिश्या रामः चिरस्य अद्य द्रष्टुं मां समुपागतः मनसाकाङ्क्षितं हि अस्य मया अपि आगमनं प्रति गम्यतां सत्कृतः रामः सभार्यः सह लक्ष्मणः प्रवेशितां समीपं मे किम् असौ न प्रवेशितः एवमुक्तस्तु मुनिना धर्मज्ञेन महात्मना अभिवाद्य अब्रवीत् शिष्यः तथा इति नियत अञ्जलिः। तदा निष्क्रम्य सम्भ्रान्तः शिष्यः लक्ष्मणम् अब्रवीत् को असौ रामः मुनिं द्रष्टुं येतु प्रविशतु स्वयं। ततो गत्वा आश्रमपदं शिष्येण सह लक्ष्मणः दर्शयामास काकुत्स्थं सीतां च जनकात्मजां। तं शिष्यः प्रश्रितं वाक्यम् अगस्त्यवचनं ब्रुवन् प्रावेशयत् यदा न्यायं सत्कारार्हं सुसत्कृतं प्रविवेश। ततो रामः सीतया सह लक्ष्मणः प्रशान्तहरिणा कीर्णम् आश्रमं हि अवलोकयन् स तत्र ब्रह्मणः स्थानम् अग्नेः स्थानं तथैव च विष्णोः स्थानं महेन्द्रस्य स्थानं चैव विवस्वतः सोमस्थानं भगस्थानं स्थानं कौबेरमेव च धातुः विधातुः स्थानं च वायोः स्थानं तथैव च स्थानं च पाशहस्तस्य वरुणस्य महात्मनः स्थानं तथैव गायत्र्या वसूनां स्थानमेव च स्थानं च नागराजस्य गरुडस्थानमेव च कार्तिकेयस्य च स्थानं धर्मस्थानं च पश्यति। ततः शिष्यैः परिवृतः मुनिरपि अभिनिष्पतत् तं दशश अग्रतो रामः मुनीनां दीप्ततेजसाम् अब्रवीत् वचनं वीरः लक्ष्मणं लक्ष्मीवर्धनं बहिः लक्ष्मण निष्क्रामति अगस्त्यः भगवान् ऋषिः औदार्येण अवगच्छामि निधानं तपसाम् इमम्। एवमुक्त्वा महाबाहुः अगस्त्यं सूर्यवक्षसं जग्राह आपतत तस्य पादौ च रघुनन्दनः अभिवादितु धर्मात्मा। तस्थौ रामः कृताञ्जलिः सीतया सह वैदेह्या। तदा रामः स लक्ष्मणः प्रतिगृह्य च काकुत्स्थम् अर्चयित्वा आसन उदकैः कुशलप्रश्नमुक्त्वा च आस्यताम् इति सः अब्रवीत्। अग्निं हुत्वा प्रदाय अर्घ्यम् अतिथीन् प्रतिपूज्य च वानप्रस्थेन धर्मेण स तेषां भोजनं ददौ। प्रथमं च उपवेश्य अथ धर्मज्ञः मुनिपुङ्गवः उवाच रामम् आसीनं प्राञ्जलिं धर्मकोविदम् अग्निं हुत्वा प्रदाय अर्घ्यम् अतिथिं प्रतिपूजयेत् अन्यथा खलु काकुत्स्थ तपस्वी सम् उदाचरन् दुस्साक्षीव परे लोके स्वानि मांसानि भक्षयेत्। राजा सर्वस्य लोकस्य धर्मचारी महारथः पूजनीयश्च मान्यश्च भवान् प्राप्तः प्रिय अतिथिः। एवमुक्तां फलैः मूलैः पुष्पैश्च अन्यैश्च राघवं पूजयित्वा यथा कामं ततो अगस्त्यः तम् अब्रवीत् इदं दिव्यं महच्छापं हेम वज्रविभूषितं वैष्णवं पुरुषव्याघ्रनिर्मितं विश्वकर्मणा अमोघः सूर्यसङ्काशः ब्रह्मदत्तः शरोत्तमः दत्तौ मम महेन्द्रेण तूणी च क्षय्यसायकौ सम्पूर्णौ निशितैः बाणैः ज्वलद्भिः इव पावकैः महाराजतकोशो अयम् असिः हेम विभूषितः। अनेन धनुषा राम हत्वा संख्ये महासुरान् आजहार श्रियं दीप्तां पुरा विष्णु दिवौकसां तद्धनुः तौ च तूणीं च शरं खड्गं च मानद जयाय गृह्णीष्व वज्रं वज्रधरो यथा। एवमुक्त्वा महातेजाः समस्तं तद् वर आयुधं दत्त्वा रामाय भगवान् अगस्त्यः पुनरब्रवीत्। इतिहासे रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 12 सर्गः। सीतारामाभ्यां नमः। 13 सर्गः। रामप्रीतोऽस्मि भद्रं ते परितुष्टोऽस्मि लक्ष्मण अभिवादयितुं यन्मां प्राप्तो स्तः सह सीतया अद्वश्रमेण वां खेदः पादते प्रचुरश्रमः व्यक्तम् उत्कण्ठते वापि मैथिली जनकात्मजा एषा च सुकुमारी च खेदैश्च न विमानिता प्राज्यदोषं वनं प्राप्ता भर्तृस्नेहप्रचोदिता यथा येषा रमते राम सख इह सीता सख तथा कुरु दुष्करं कृतवती येषा वने त्वाम् अभिगच्छति एषा हि प्रकृतिः स्त्रीणाम् सृष्टेः रघुनन्दन समस्तम् अनुरज्यन्ते विषमस्तं त्यजन्ति च शत्रुहृदानां लोलत्वं शस्त्राणां तीक्ष्णतां तथा
शतह्रदानां लोलत्वं शस्त्राणां तीक्ष्णतां तथा गरुड अनिलयोः शैक्रियम् अनुगच्छन्ति योषितः इयं तु भवतः भार्या दोषैः एतैः विवर्जिता श्लाघ्या च व्यपदेश्या च यथा देवीषु अरुन्धती अलङ्कृतो अयं देशश्च यत्र सौमित्रिणा सह वैदेह्या च अनया राम वत्स्यसि त्वम् अरिन्दम एवमुक्तस्तु मुनिना राघवः संयताञ्जलिः उवाच प्रश्रितं वाक्यं ऋषिं दीप्तमिव अनलं धन्यो अस्मि अनुगृहीतोऽस्मि यस्य मे मुनिपुङ्गवः गुणैः स भ्रातृः भार्यस्य गुरुः नः परितुष्यति किं तु व्यादिश मे देशं स उदकं बहुकाननं यत्र आश्रमपदं कृत्वा वसेयं निरतः सुखं ततो अब्रवीत् मुनिश्रेष्ठः श्रुत्वा रामस्य भाषितं ध्यात्वा मुहूर्तं धर्मात्मा तथा उवाच वचः शुभम् इतो द्वियोजने तात बहुमूल्य फलोदकः देशः बहुमृगः श्रीमान् पञ्चवटी अभिविश्रुतः तत्र गत्वा आश्रमपदं कृत्वा सौमित्रिणा सह रमस्व त्वं पितुर्वाक्यं यथोक्तम् अनुपालयन् विदितः हि एष वृत्तान्तः मम सर्वस्थव अनग तपसश्च प्रभावेण श्रेखात् दशरथस्य च हृदयस्थं च ते छन्दः विज्ञातं तपसा मया इह वासं प्रतिज्ञाय मया सह तपोवने अतश्च त्वामहं ब्रूमि गच्छ पञ्चवटीमिति स हि रम्यः वनोद्देशः मैथिली तत्र रंस्यते स देशः श्लाघनीयश्च न अतिदूरे च राघव गोदावर्याः समीपे च मैथिली तत्र रंस्यते प्राज्यमूलफलैश्चैव नानादिजगणैः युतः विविक्तश्च महाबाहो पुण्यः रम्यस्तथैव च भवानपि सदाचारः शक्तश्च परिरक्षणे अपि च अत्र वसन् राम तापसान् पालयिष्यसि एतद् आलक्ष्यते वीरवधूकानां महावनम् उत्तरेण अस्य गन्तव्यं न्यग्रोधम् अपि गच्छता ततः स्थलम् उपारुह्य पर्वतस्य अविदूरतः ख्यातः पञ्चवटी इत्येव नित्यपुष्पितकाननः अगस्त्येन एव मुक्तस्तु रामः सौमित्रिणा सह सत्कृत्य आमन्त्रयामास तं ऋषिं सत्यवादिनं तौ तु तेन अभ्यनुज्ञातौ कृतपाद अभिवन्दनौ तम् आश्रमं पञ्चवटीं जग्मतुः सह सीतया गृहीतचापौ तु नराधिप आत्मजौ विषक्ततूणीः समरेषु अकातरौ यथा उपदिष्टेन पतामहर्षिणा प्रजग्मतुः पञ्चवटीं समाहितौ इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 13 सर्गः सीतारामाभ्यां नमः। 14 सर्गः अथ पञ्चवटीं गच्छन् अन्तरारघुनन्दनः आससाद महाकाव्यं रुद्रं भीमपराक्रमं तं दृष्ट्वा तौ महाभागौ वनस्थं रामलक्ष्मणौ मेनाते राक्षसं पक्षिं ब्रुवाणौ को भवानिति ततो मधुरया वाचा सौम्यया प्रीणयन्निव उवाच वत्स मां विद्धि पयस्यं पितुरात्मनः स तं पितृसखं मत्वा पूजयामास राघवः स तस्य कुलम् अव्यग्रम् अथ पप्रच्छ नाम च रामस्य वचनं श्रुत्वा कुलमात्मानमेव च आचक्षे द्विजः तस्मै सर्वभूतसमुद्भवं पूर्वकाले महाबाहो ये प्रजापतयः अभवन् तान् मे निगदतः सर्वान् आदितः शृणु राघव कर्दमः प्रथमस्तेषां विकृतः तदनन्तरं शेषश्च संश्रयश्चैव बहुपुत्रश्च वीर्यवान् स्थाणुः मरीचिः अत्रिश्च क्रतुश्चैव महाबलः पुलस्त्यश्च अंगिराश्चैव प्रचेताः पुलकस्तथा दक्षः विवस्वान् अपरः अरिष्ठनेमिः च राघव कश्यपश्च महातेजाः तेषामासीत् च पश्चिमः प्रजापतेः तु दक्षस्य बभूः इति विश्रुताः षष्ठिः दुहितरः राम यशस्विन्यः महायशः कश्यपः प्रतिजग्राह तासाम् अष्टौ सुमध्यमाः अदितिं च दितिं चैव धनुमपि च कालकां ताम्रां क्रोधवशां चैव मनुं चापि अनलाम् अपि तास्तु कन्याः ततः प्रीतः कश्यपः पुनरब्रवीत् पुत्रां त्रैलोक्यभर्तॄन् वै जनयिष्यत मत्समान् अदितिः तन्मना राम दितिश्च धनुरेव च कालका च महाबाहो शेषासु शेषाः तु अमनसः अभवन् आदित्यां जज्ञिरे देवाः 33 अरिन्दम आदित्या वसवः रुद्राः अश्विनौ च परन्तप दितिः
तु अजनयत् पुत्रान् दैत्यांस्तात यशस्विनः तेषां यं वसुमती पुरा आसीत् स वन अर्णवा धनुः तु अजनयत् पुत्रम् अश्वग्रीवम् अरिन्दम नरकं कालकं चैव कालकापि व्यजायथ क्रौञ्चीं वासीं तथा शेनीं धृतराष्ट्रीं तथा शुकीं तां राजु तु शुशुवे कन्याः पञ्चयेत लोकविश्रुताः उलूकान् जनयत् क्रौञ्जी बासी बासान् व्यजायथ शेनी श्येनांश गृध्रांश्च व्यजायथ सुतेजसः धृतराष्ट्री तु हंसांश्च कलहंसांश्च सर्वशः चक्रवाकांश भद्रं ते विजज्ञे सापि भामिनी शुकी नतां विजज्ञे तो नतायां विनता सुता दशक्रोधवशा नाम राम विजज्ञे अपि आत्मसम्भवाः मृगीं च मृगवन्दां च हरिं भद्रमदाम् अपि मातङ्गीमत शार्दूलीं श्वेतां च सुरभीं तथा सर्वलक्षणसम्पन्नां सुरसां कटुकामपि सुरसां कद्रुकामपि अपत्यं तु मृगाः सर्वे मृगया नरवरोत्तम ऋक्षाश्च मृगमन्दायाः सृमराश्च चमराः ततस्तु इरावतीं नाम जज्ञे भद्रमदा सुधां तस्यास्तु ऐरावतः पुत्रः लोकनाथः महागजः हर्याश्च हरयः अपत्यं वानराश्च तपस्विनः गोलाङ्गूलाश्च शार्दूली व्याघ्रांश्च अजनयत् सुतान् मातङ्ग्यासु अथ मातङ्गा अपत्यं मनुजर्षभ दिशागजं तु काकुस्थ श्वेता व्यजनयत् सुतं ततो दुहितरौ राम सुरभिः द्वे व्यजायथ रोहिणीं नाम भद्रं ते गन्धर्वीं च यशस्विनी रोहिणी अजनयत् गावः गन्धर्वी वाजिनः सुतान् सुरसा अजनयत् नागान् राम कद्रुश्च पन्नगान् मनुष्यान् अजनयत् कश्यपस्य महात्मनः ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रांश मनुजऋषभ मुखतः ब्राह्मणा जाता उरसः क्षत्रियाः तथा ऊरुभ्यां जक्किरे वैश्याः पद्भ्यां शूद्रा इति श्रुतिः सर्वान् पुष्यफलान् वृक्षान् अनलापि व्यजायथ विनता च शुकी पौत्री कद्रुश्च सुरसा स्वसा कद्रुः नागसहस्रं तु विजज्ञे धरणीधरान् द्वौ पुत्र विनतायाः तु गरुडः अरुण एव च तस्मात् जातः अहम् अरुणात् सम्पातिश्च मम अग्रजः जटायुः इति मां विद्धि शेनीपुत्रम् अरिन्दम सो अहं वाससहायस्ते भविष्यामि यदीच्छसि इदं दुर्गं हि कान्तारं मृगराक्षससेवितं सीतां च ताता रक्षिष्ये त्वयि याते स लक्ष्मणे जटायुं तु परिपूज्य राघवः मुदा परिष्वज्य च सन्नतः अभवत् पितुर्हि शुश्राव सखित्वम् आत्मवान् जटायुषा सङ्कथितं पुनः स तत्र सीता परिदाय मैथिलीं सहैव तेन अतिबलेन पक्षिणा जगामतां पञ्चवटीं स लक्ष्मणः रिपून् दिदक्षन् शलभान् इव अनलः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 14 सर्गः सीतारामाभ्यां नमः 15 सर्गः ततः पञ्चवटीं गत्वा नानाव्याळमृगायुधाम् उवाच लक्ष्मणं रामः भ्रातरं दीप्ततेजसम् आगताः स्म यथा उद्दिष्टं यं देशं मुनिः अब्रवीत् अयं पञ्चवटी देशः सौम्य पुष्पितकाननः सर्वतः चार्यतां दृष्टिः कानने निपुणो हि असि आश्रमः कतरस्मिन्नः देशे भवति सम्मतः रमते यत्र वैदेही त्वम् अहं चैव लक्ष्मण तादृशः दृश्यतां देशः सन्निकृष्टजलाशयः वनरामण्यकं यत्र जलरामण्यकं तथा सन्निकृष्टं च यस्मिंस्तु समित् पुष्पकुशोदकम् एवमुक्तस्तु रामेण लक्ष्मणः सम्यत अञ्जलिः सीता समक्षं काकुस्थम् इदं वचनमब्रवीत् परवानस्मि काकुस्थ त्वयि वर्षशतं स्थिते स्वयं तु रुचिरे देशे क्रियतामिति तां मां वद सुप्रीतः तेन वाक्येन लक्ष्मणस्य महादितिः विमृशन् रोचयामास देशं सर्वगुणान्वितं स तं रुचिरमाक्रम्य देशम् आश्रमकर्मणि हस्ते गृहीत्वा हस्तेन रामः सौमित्र्यम् अब्रवीत्
अयं देशः समः श्रीमान् पुष्पितैः तरुभिः वृतः इह आश्रमपदं रम्यं यतावत् कर्तुमर्हसि इयम् आदित्यसङ्काशैः पद्मैः सुरभिगन्धिभिः अदूरे दृश्यते रम्या पद्मिनी पद्मशोभिता यथा आख्यातम् अगस्त्येन मुनिना भावितात्मना इयं गोदावरी रम्या पुष्पितैः तरुभिर्वृता हंसकारण्डवाक्येन चक्रवाकोपशोभिता न अतिदूरेण च आसन्ने मृगयूथ निपीडिता मयूरनादिता रम्याः प्रांशवः बहुकन्दराः दृश्यन्ते गिरयः सौम्यपुल्लैः तरुभिः आवृताः सौवर्णैः राजतैः ताम्रैः देशे देशे तथा शुभैः गवाक्षिता इव आभान्ति गजाः परमभक्तिभिः सालैस्थालैस्तमालैश्च खर्जूरैः पनसैः द्रुमैः निवारैः तिनिशैश्चैव पुन्नागैश्च उपशोभिताः चूतैः अशोकैः तिलकैः केतकैरपि चम्पकैः पुष्पगुल्मलता उपेतैः तैः तरुभिः आवृताः चन्दनैश्च चन्दनैः नीपैः पर्णासैः लकुचैरपि दव अश्वकर्ण कदिरैः शमी किंशुकपाटलैः इदं पुण्यम् इदं रम्यम् इदं बहुमृगद्विजम् इह वत्स्याम सौमित्रे सार्धम् एतेन पक्षिणा एवमुक्तस्तु रामेण लक्ष्मणः परवीरः अचिरेण आश्रमं भ्रातुः चकार महाबलः पर्णशालां सुविपुलां तत्र सङ्गातं मृत्तिकां सुस्तम्भां मस्करैः दीर्घैः कृतवंशां सुशोभनां शमीशाखाभिः आस्तीर्य दृढपाश अवभाषितां कुशकाशशरैः पर्णैः सुपरिच्छादितां तथा समीकृततलां रम्यां चकारसु महाबलः निवासं राघवस्य अर्थे प्रेक्षणीयमनुत्तमं स गत्वा लक्ष्मणः श्रीमान् नदीं गोदावरीं तदा स्नात्वा पद्मानि च आदाय स फलः पुनरागतः ततः पुष्पबलिं कृत्वा शान्तिं च स यदाविधि दर्शयामास रामास्य तद् आश्रमपदं कृतं स तं दृष्ट्वा कृतं सौम्यम् आश्रमं सह सीतया राघवः पर्णशालायां हर्षमाहरयत् परं सुसंहृष्टः परिष्वज्य बाहुभ्यां लक्ष्मणं तदा अतिस्निग्धं च गाढं च वचनं च इदमब्रवीत् प्रीतो अस्मि ते महत्कर्म त्वया कृतमिदं प्रभो प्रदेयो यन्निमित्तं ते परिष्वगः मया कृतः भावज्ञेन कृतज्ञेन धर्मज्ञेन च लक्ष्मण त्वया पुत्रेण धर्मात्मा न संवृत्तः पिता मम एवं लक्ष्मणमुक्त्वा तु राघवः लक्ष्मीवर्धनः तस्मिन् देशे बहुफले न्यवसत् सुखं सुखी कञ्चित् कालं स धर्मात्मा सीतया लक्ष्मणेन च अन्वास्यमानः न्यवसत् स्वर्लोके यथा अमरः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 15 सर्गः सीतारामाभ्यां नमः। 16 सर्गः वसतस्तस्य तु सुखं राघवस्य महात्मनः शरद्विपाये हेमन्तऋतुः इष्टः प्रवर्तत स कदाचित् प्रभातायां शर्वर्यां रघुनन्दनः प्रययो अभिषेकार्थं रम्यां गोदावरीं नदी प्रह्वः कलशहस्तस्तु सीतया सह वीर्यवान् पृष्ठतः अनुव्रजन् भ्राता सौमित्रिः इदमब्रवीत् अयं स कालः सम्प्राप्तः प्रियः यस्ते प्रियं वद अलङ्कृत इव आभाति येन संवत्सरः शुभः निहारपरुषः लोकः पृथ्वी सस्यमालिनी जलानि उपभोग्यानि अनुपभोग्यानि सुभगाः हव्यवाहनः नव अग्रयणपूजाभिः अभ्यर्च्य पितृदेवताः कृत अग्रयणकाः काले सन्तक विगतकल्मषाः प्राज्यकामाः जनपदाः सम्पन्नतरगोरसाः विचरन्ति महीपालाः यात्रार्थं विजिगीषवः सेवमाने दृढं सूर्ये दिशम् अन्तकसेवितां विहीनतिलका इव स्त्री न उत्तरादिक् प्रकाशते प्रकृत्या हिमकोशाढ्यः दूरसूर्यश्च साम्प्रतं यथार्थनामा सुव्यक्तं हिमवान् गिरिः अत्यंत सुख संचारा मध्याह्ने स्पर्शतः सुखाः दिवसाः सुभग आदित्याश्छाया सलिलदुर्भगाः मृदुः सूर्याः सुनिहाराः पटुशीताः स मारुताः
शून्य अरण्या हिमध्वस्ता दिवसा भान्ति साम्प्रतं निवृत्त आकाशशयनाः पुष्यनीता हिमारुणाः शीतवृद्धतर शीतवृद्धतरायामाः त्रियामा यान्ति साम्प्रतं रविसङ्क्रान्तसौभाग्य तुषीर अरुणमण्डलः निश्वासान्ध इव अदर्शः चन्द्रमा न प्रकाशते ज्योत्स्ना तुषारमलिना पौर्णमास्यां न राजते सीता इव च आतपश्यामा लक्ष्यते न च शोभते प्रकृत्या शीतलस्पर्शाः हिमविद्धश्च साम्प्रतं प्रवाति पश्चिमः वायुः काले द्विगुणशीतलः बाष्पच्छन्नानि अरण्यानि यव गोधूमवन्ति च शोभन्ते अभ्युदिते सूर्ये नदद्भिः क्रौञ्चसारसैः कर्जूरपुष्पाकृतिभिः केशिरोभिः पूर्णतण्डुलैः शोभन्ते किञ्चिदालम्बाः शालयः कनकप्रभाः मयूकैः उपसर्पद्भिः हिमनिहारसंवृतैः दूरम् अभ्युदितः सूर्यः शशाङ्क इव लक्ष्यते आग्राह्य वीर्यः पूर्वाह्ने मध्याह्ने स्पृशतः सुखः संरक्तः किञ्चित् अपाण्डुरत् आतपः शोभते शितौ आवश्याय निपातेन किञ्चित् प्रक्लिन्नशाद्वला वनानां शोभते भूमिः निविष्ट तरुण आतपा स्पृशन् सुविपुलं शीतं मुदकं दिरदः सुखम् अत्यन्तः त्रिषितः वन्यः प्रतिसंहरते करम् एते हि समुपासीना विहगा जलचारिणः न अवगाहन्ति सलिलम् अप्रगल्भा इव आहवम् आवश्याय तमो नब्दाः नीहार तमसावृताः प्रसुप्ता इव लक्ष्यन्ते विपुष्पा वनराजयः बाष्पसञ्चन्नसलिला ऋतविज्ञेयसारसाः हिमार्द्रवालुकैः तीरैः सरितः भान्ति साम्प्रतं तुषारपतनाच्चैव मृदुत्वाद् भास्करस्य च शैत्याद् अगाग्रस्तम् अपि प्रायेण रसज्वलं जर्जरितैः पत्रैः शीर्णकेसरकर्णिकैः नालशेषा हिमध्वस्ता न भान्ति कमलाकराः अस्मिंस्तु पुरुषव्याघ्रकाले दुःखसमन्वितः तपश्चरति धर्मात्मा त्वद्भक्त्या भरतः पुरे त्यक्त्वा राज्यं च मानं च भोगांश्च विविधान् बहून् तपसि नियत आहारः शेते पीते महीतले सोऽपि वेलाम् इमां नूनम् अभिषेकार्थम् उद्यतः वृतः प्रकृतिभिः नित्यं प्रयाति सरयूं नदी अत्यन्त सुखसमृद्धः सुकुमारः हिमार्दितः कथं तु अपररात्रेषु सरयूम् अवगाहते पत्र ईक्षणः श्यामः श्रीमान् उदरो महान् धर्मज्ञः सत्यवादी च निषेवः जितेन्द्रियः प्रिय अभिभाषी मधुरः दीर्घबाहुः अरिन्दमः संत्यज्य विविधान् सौख्यान् आर्यं सर्वात्मनाश्रितः जितः स्वर्गः तव भ्रात्रा भरतेन महात्मना वनस्थम् अपि तापस्ये यः त्वाम् अनुविधीयते न पुत्रम् अनुवर्तन्ते मातृकं विपदा इति ख्यातः लोकप्रवादो अयं भरतेन अन्यथा कृतः भर्ता दशरथः यस्याः साधुश्च भरतः सुतः कथं नु सा अम्बा कैकेयी तादृशी क्रूरदर्शिनी इत्येवं लक्ष्मणे वाक्यं स्नेहात् वदति धार्मिके परिवादं जनन्याः तम् असहन् राघवः अब्रवीत् न ते अम्बा मध्यमाता गर्हितव्या कदाचन तामेव इक्ष्वाकुनाथस्य भरतस्य कथां कुरु निश्चिता एव हि मे बुद्धिः वनवासे दृढव्रता भरतस्नेहसन्तप्ता बालिशी क्रियते पुनः
संस्मरामि अस्य वाक्यानि प्रियाणि मधुराणि च हृद्यानि अमृतकल्पानि मनप्रह्लादनानि च कदा हि अहं समेष्यामि भरतेन महात्मना शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन इत्येवं विलपन् तत्र प्राप्य गोदावरीं नदीं चक्रे अभिषेकं काकुत्स्थः स अनुजः सह सीतया तर्पयित्वा सलिलैः तैः पितॄन् दैवतानपि स्तुवन्ति स्म उदितं भो सूर्यं देवताश्च तथा अनगाः कृत अभिषेकः सरराजरामः सीता अद्वितीयः सह लक्ष्मणेन कृत अभिषेकः तु अगराजपुत्र्या रुद्रः स नन्दिः भगवान् इव ईशः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 16 सर्गः सीतारामाभ्यां नमः 16 सर्गः कृत अभिषेकः रामस्तु सीता सौमित्रिरेव च तस्मात् गोदावरी तीरात् ततो जग्मुः स्व आश्रमं तम् उपागम्य राघवः सह लक्ष्मणः कृत्वा पौर्वाह्निकं कर्म पर्णशालाम् उपागमत् उवास सुखितः तत्र पूज्यमानः महर्षिभिः स रामः पर्णशालायाम् आसीनः सह सीतया वीरराज महाबाहुः चित्रया चन्द्रमा इव लक्ष्मणेन सह भ्रात्रा चकार विविधाः कथाः आसीनस्य रामस्य कदा संसक्तचेतसः तं देशं राक्षसी काचिदाजगाम यदृच्छया सा तु शूर्पणखा नाम दशग्रीवस्य रक्षसः भगिनी रामम् आसाद्य ददश त्रिदशोपमं दीप्तास्यं च महाबाहुं पद्मपत्र आयतईक्षणं गजविक्रान्तगमनं जटामण्डलधारिणं सुकुमारं महासत्त्वं पार्थिव व्यञ्जन अन्वितं रामम् इन्दीवरश्यामं कन्दर्पसदृशप्रभं बभूव इन्द्रोपमं दृष्ट्वा राक्षसी काममोहिता सुमुखं दुर्मुखी रामं वृत्तमद्यं महोदरी विशालाक्षं विरूपाक्षी सुकेशं ताम्रमूर्धजा प्रियरूपं विरूपा सा सस्वरं भैरवस्वना तरुणं दारुणा वृद्धा दक्षिणं वामभाषिणी न्यायवृत्तं सुदुर्वृत्ता प्रियम् अप्रियदर्शना शरीरज समाविष्टा राक्षसी राममब्रवीत् जठितापसवेशेन सभार्यः शरचापदृक् आगतः त्वम् इमं देशं कथं राक्षससेवितं किम् आगमनकृत्यं ते तत्त्वम् आख्यातुमर्हसि एवमुक्तः तु राक्षस्या शूर्पणख्या परन्तपः ऋजुबुद्धितया सर्वम् आख्यातुम् उपचक्रमे आसीत् दशरथो नाम राजा 13 विक्रमः तस्य अहम् अग्रजः पुत्रः रामः नाम जनैः श्रुतः भ्राता अयं लक्ष्मणः नाम यवीयान् माम् अनुवृतः इयं भार्या च वैदेही मम सीता इति विश्रुता नियोगात् तु नरेन्द्रस्य पितुः मातुश्च यन्त्रितः धर्मार्थं धर्मकाङ्क्षी च वनं वस्तुमिह आगतः त्वां तु वेदितुमिच्छामि कस्य त्वं काशी कस्य वा त्वं हि तावत् मनोज्ञ अंगी राक्षसी प्रतिभासि मे इह वा किन्निमित्तं त्वम् आगता ब्रूहि तत्त्वतः सा अब्रवीत् वचनं श्रुत्वा राक्षसी मदन अर्दिता श्रूयतां राम तत्त्वार्थं वक्ष्यामि वचनं मम अहं शूर्पणखा नाम राक्षसी कामरूपिणी अरण्यं विचरामि इदम् एका सर्वभयङ्करा रावणो नाम मे भ्राता यदि ते श्रोत्रमागतः वीरः विश्रवसः पुत्रः यदि ते श्रोत्रमागतः प्रवृद्धनिद्रश्च सदा कुम्भकर्णः महाबलः विभीषणस्तु धर्मात्मा न तो राक्षसचेष्टितः प्रख्यातवीर्यौ च रणे भ्रातरौ करदूषणौ तान् अहं सम् अतिक्रान्तां राम त्वां पूर्वदर्शनात् समुपेता अस्मि भावेन भ्रातरं पुरुषोत्तमम् अहं प्रभावसम्पन्ना स्वच्छन्दबलगामिनी चिराय भव भर्ता मे सीतया किं करिष्यसि विकृता च विरूपा च न सा इयं सदृशी तव अहमेव अनुरूपा ते भार्यारूपेण पश्य माम् इमं विरूपाम् असतीं कराळां निर्नथ उदरीम् अनेन सह ते भ्रात्रा भविष्यामि मानुषीम् ततः पर्वतशृङ्गाणि वनानि विविधानि च पश्यन् सह मया कामी दण्डकान् विचरिष्यसि इत्येवमुक्तः काकुत्स्थः प्रहस्य मदिरेक्षणाम् इदं वचनमारेभे वक्तुं वाक्यमिशारदः इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 17 सर्गः सीतारामाभ्यां नमः।
अष्टादश सर्गः। तां तु शूर्पणखां रामः कामपाश अवपाशितां स्वेच्छया श्लक्ष्णया वाचा स्मितपूर्वम् अथ अब्रवीत्। कृतदारो अस्मि भवती भार्या इयं दयिता मम त्वद्विदानां तु नारीणां सुदुःखा सपत्नता अनुजस्तु एष मे भ्राता शीलवान् प्रियदर्शनः श्रीमान् अकृतदारश्च लक्ष्मणः नाम वीर्यवान् अपूर्वी भार्यया च अर्ति तरणः प्रियदर्शनः अनुरूपश्च ते भर्ता रूपस्य अस्य भविष्यति एवं भज विशालाक्षी भर्तारं भ्रातरं मम असपत्नावरारोहे मेरुम् अर्कप्रवायता इति रामेण सा प्रोक्ता राक्षसी काममोहिता विसृज्य रामं सहसा ततो लक्ष्मणमब्रवीत् अस्य रूपस्य ते युक्ता भार्या अहं वरवर्णिनी मया सह सुखं सर्वान् दण्डकान् विचरिष्यसि एवमुक्तस्तु सौमित्री राक्षस्या वाक्यकोविदः ततः शूर्पणखीं स्मित्वा लक्ष्मणः युक्तमब्रवीत् कथं दासस्य मे दासी भार्या भवितुमिच्छसि सो अहम् आर्येण परवान् भ्रात्रा कमलवर्णिनी समृद्धार्थस्य सिद्धार्था मुदित अमलवर्णिनी आर्यस्य त्वं विशालाक्षी भार्या भव यवीयसि एतां विरूपाम् असतीं कराळां निर्णत उदरी भार्यां वृद्धां परित्यज्य त्वामेव एष भजिष्यति को हि रूपमिदं श्रेष्ठं सन्त्यज्य वरवर्णिनी मानुषीषु वरारोहे कुर्याद्भावं विचक्षणः इति सा लक्ष्मणेन उक्ता कराळा निर्णत उदरी मन्यते तद्वचः सत्यं परिहास अविचक्षणा सा रामं पर्णशालायाम् उपविष्टं परन्तपं सीतया सह दुर्दर्शम् अब्रवीत् काममोहिता इमां विरूपाम् असतीं कराळां निर्णतोदरीं वृद्धां भार्याम् अवष्टभ्य न मां त्वं बहुमन्यसे अद्य इमां भक्षयिष्यामि पश्यतः तव मानुषीं त्वया सह चरिष्यामि निःसपत्तना यथा सुखम् इत्युक्त्वा मृषशावाक्षीम् अलातसदृश ईक्षणा अभ्यगच्छत् सुसंकृता महा उल्का रोहिणीमिव तां मृत्युपाश प्रतिमाम् आपतन्ति महाबलः विगृह्य रामः कुपितः ततो लक्ष्मणमब्रवीत् क्रूरैः अनार्यैः सौमित्रे परिहास कथञ्चन न कार्यः पश्य वैदेहीं कथञ्चित् सौम्यजीवितम् इमां विरूपाम् असतीम् अतिमत्तां महोदरीं राक्षसीं पुरुषव्याघ्र विरूपयितुम् अर्हसि इत्युक्तः लक्ष्मणः तस्याः क्रुद्धः रामस्य पश्यतः उद्धृत्य खड्गं चिच्छेद कर्णनासे महाबलः निकृतकर्णनासा तु विस्वरं सा विनद्य च यथागतं प्रदुद्राव घोरा शूर्पणखावनं सा विरूपा महाघोरा राक्षसी शोणित उच्चिता ननाद विविधान् नादान् यथा प्रावृषितो यदः सा विक्षरन्ती सुरुधिरं बहुधा घोरदर्शना प्रगृह्य बाहु गर्जन्ती प्रविवेश महावनं ततस्तु सा राक्षससङ्गसंवृतं खरं जनस्थानगतं विरूपिता उपेति तं भ्रातरम् उग्रतेजसं पपादभूमौ गगनात् यथा अशनिः ततः स भार्यां भयमोहमूर्छिता स लक्ष्मणं राघवम् आगतं वनं विरूपणं च आत्मनि शोणित उच्चिता शशंस सर्वं भगिनीकरस्य सा इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 18 सर्गः। सीतारामाभ्यां नमः। 19 सर्गः। तां तथा पतितं दृष्ट्वा विरूपां शोणित उच्चिता भगिनीं क्रोधसन्तप्तः करः पप्रच्छ राक्षसः उत्तिष्ठ तावदाख्याहि प्रमोहं जहि सम्भ्रमं व्यक्तम् आख्याहि केन त्वम् एवं रूपा विरूपिता कः कृष्णसर्प आसीनम् आशीविषम् अनागसं तुदति अभिसम् आपन्नम् अङ्गुली अग्रेण लीलया कालपाशं समासृज्य कण्ठे मोहात् न बुध्यते यः त्वाम् अद्य सम् आसाद्य पीतवान् विषम् उत्तमं बलविक्रमसम्पन्ना कामगा कामरूपिणी इमाम् अवस्थां नीता त्वं केन अन्तक समागता देवगन्धर्वभूतानां ऋषीणां च महात्मना को अयमेवं महावीर्यः त्वां विरूपां चकारः न हि पश्यामि अहं लोके यः कुर्यात् मम विप्रियम् अमरेषु सहस्राक्षं महेन्द्रं पाकशासनम् अद्य अहं मार्गणैः प्राणान् आधास्ये जीवित अन्तगैः सलिले क्षीरमासक्तं निष्पिबन् इव सारसः
निगत्य मया संख्ये शरसंकृतमर्मणः स फेनं रुधिरं कस्य मेदिनी पातुमिच्छति कस्य पत्ररथाः कायात् मांसम् उत्कृत्य संगताः प्रहृष्टाः भक्षयिष्यन्ति निगतस्य मया रणे तं न देवा न गन्धर्वा न पिशाचा न राक्षसाः मया अपकृष्टं कृपणं शक्ताः त्रातुं महा आहवे उपलभ्य शनैः संज्ञां तं मे शंसितुमर्हसि येन त्वं दुर्विनीतेन वने विक्रम्य निर्जिता इति भ्रातुर्वचः श्रुत्वा क्रुद्धस्य च विशेषतः ततः शूर्पणखा वाक्यं स बाष्पम् इदमब्रवीत् तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिन अम्बरौ फलमूल अशनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्य आस्थां भ्रातरौ रामलक्ष्मणौ गन्धर्वराजप्रतिमौ पार्थिव व्यञ्जन अन्वितौ देवौ वा दानवौ एतौ न तर्कयितुम् उत्सहे तरुणी रूपसम्पन्ना सर्व आभरणभूषिता दृष्टा तत्र मया नारी तयोः मध्ये सुमध्यमा ताभ्यामुभाभ्यां सम्भूय प्रमदामधिकृत्य ताम् इमाम् अवस्थां नीता अहं यथा अनाथा असती तथा तस्याः च अनृजुवृत्तायाः तयोश्च हतयोः अहं सफेनं पातुमिच्छामि रुधिरं रणमूर्धनि एष ते मे प्रथमः कामः कृतः तत्र त्वया भवेत् तस्याः तयोश्च रुधिरं पिबेमि अहम् आहवे इति तस्यां ब्रुवाणायां 14 महाबलान् व्याधिदेशकरक्रुद्धः राक्षसानन्तकोपमान् मानुषौ शस्त्रसम्पन्नौ क्षीरकृष्णाजिनाम्बरौ प्रविष्टौ दण्डकारण्यं घोरं प्रमदया सह तौ हत्वा तां च दुर्वृत्ताम् उपावर्तितुम् अर्हत इयं च भगिनी तेषां रुधिरं मम पास्यति मनोरथः अयमिष्टः अस्याः भगिन्या मनोरथः अयम् इष्टः अस्या भगिन्या मम राक्षसाः शीघ्रं सम्पाद्यतां गत्वा तौ प्रमत्य स्वतेजसा युष्माभिः निहतौ दृष्ट्वा तौ उभौ भ्रातरौ रणे इयं प्रहृष्टा मुदिता रुधिरं यदि पास्यति इति प्रतिसमादिष्टाः राक्षसाः ते 14 तत्र जग्मुः तया सार्धं घना वात ईरिता इव इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 19 सर्गः सीतारामाभ्यां नमः 20 सर्गः ततः शूर्पणखा घोरा राघव आश्रममागता राक्षसान् आचचक्षे तौ भ्रातरौ सह सीतया ते रामं पर्णशालायाम् उपविष्टं महाबलं ददृशुः सीतया सार्धं लक्ष्मणेनापि सेवितं तां दृष्ट्वा राघवः श्रीमान् आगतान् तांश्च राक्षसान् अब्रवीत् भ्रातरं रामः लक्ष्मणं दीप्ततेजसं मुहूर्तं भव सौमित्रे सीतायाः प्रत्यनन्तरः इमान् अस्या वदिष्यामि पदवीम् आगतानिह वाक्यमेतत् ततः श्रुत्वा रामस्य विदितत्मनः तथा इति लक्ष्मणः वाक्यं राघवस्य प्रपूजयन् राघवो अपि महच्छापं चामीकरविभूषितं चकार सज्यं धर्मात्मा तानि रक्षांसि च अब्रवीत् पुत्रौ दशरथस्य आवां भ्रातरौ रामलक्ष्मणौ प्रविष्टौ सीतया सार्धं दुश्चरं दण्डकावनं फलमूल अशनौ दान्तौ तापसौ ब्रह्मचारिणौ वसन्तौ दण्डकारण्ये किमर्थम् उपहिंसत युष्मान् पापात्मकान् हन्तुं विप्रकारान् महा आहवे ऋषीणां तु नियोगेन सम्प्राप्तः शरासनः तिष्ठता एव अत्र सन्तुष्टा न उपवर्तितुम् अर्हतः यदि प्राणैः इह अर्थः वः निवर्थद्वं निशाचराः तस्य तद्वचनं श्रुत्वा राक्षसाः ते 14 ऊचुः वाचं सुसंक्रुद्धाः ब्रह्मज्ञाः शूलपाणयः संरक्तनयना घोरा रामं संरक्तलोचनं परुषा मधुर आभाषं हृष्टा दुष्टपराक्रमं क्रोधम् उत्पाद्य नः भर्तुः करस्य महात्मनः त्वमेव हास्यसे प्राणान् सद्यः अस्माभिः हतो युधि काजीते शक्तिः एकस्य बहूनां रणमूर्धनि अस्माकम् अग्रतः स्थातुं किं पुनः योद्धुम् आहवे येभिः बाहुप्रयुक्तैश्च परिगैः शूलपट्टिशैः प्राणां त्यक्षसि वीर्यं च धनुश्च करपीडितम् इत्येवमुक्ता संरब्धा राक्षसाः ते 14 उद्यत आयुधनिस्त्रिंशाः राममेव अभिदुद्रुवुः चिक्षिपुः तानि शूलानि राघवं प्रति दुर्जयं तानि शूलानि काकुत्स्थः समस्तानि सदुर्दश तावद्भिः एव चिच्छेद शरैः काञ्चनभूषितैः ततः पश्चात् महातेजा नाराचान् सूर्यसन्निभान् जग्राह परमक्रुद्धश्च क्रुधः 14 शिलाशितान् गृहीत्वा धनुरायम्य लक्ष्यान्
उद्दिश्य राक्षसान् मुमोच राघवः बाणान् वज्रानिव शतक्रतुः ते भित्त्वा राक्षसां वेगात् वक्षांसि रुधिरप्लुताः निष्पेतुः तदा भूम वल्मीकाद् इव पन्नगाः तैः भग्नहृदयाः भूमौ छिन्नमूला इव द्रुमाः निपेतुः शोणितस्नाथाः विकृता विगत असवः तान् भूमौ पतितान् दृष्ट्वा राक्षसी क्रोधमूर्छिता उपगम्य करं सातु किञ्चित् संशुष्कशोणिता पपात पुनरेव आर्ता स निर्यासा इव वल्लरी प्रातुः समीपे शोकार्ता ससर्ज निनदं महत् सस्वरं मुमुचे बाष्पं विवर्णवदना तदा निपातितान् प्रेक्ष्य रणे तु राक्षसान् प्रधाविता शूर्पणखा पुनस्ततः वदं च तेषां निखिलेन रक्षसां शशंस सर्वं भगिनीकरस्य सा इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 20 सर्गः। सीतारामाभ्यां नमः।